श्रीमद्भागवतम प्रथमस्कंदः अथ अष्टादशोऽध्यायः। सूत उवाच, यो वै द्रोण्यास्त विप्लुष्टो नामातुरुदरे मृतः, अनुग्रहाद् भगवतः कृष्णस्याद्भूतकर्मणः। ब्रह्मा कोऽपि थिदाद् यस्त तक्षकात् प्राणविप्लवात्, न सम्मोहरूभयाद् भगवत्यार्पिता सयः। उत्सृज्य सर्वतः सङ्गम् विज्ञात्याजित संस्थितिः, वैयासक्येर्जर्होशिष्यो गङ्गायां स्वं कलेवरं। नोत्तमश्लोकवार्तानां जूषतां तत्कथामृतं, स्यात्सम्प्रभोष्टकालेऽपि स्मरतां तत्पदाम्बुजं। तावत् कलिर्न प्रभवेत् प्रविष्टोऽपीह सर्वतः, यावदीशो महानुर्वा माभिमन्येव एकराट्। यस्मिन् महनीयर्हेव भगवानुत ससर्जगाम, तदैवेहानुवृत्तोष्या वधर्म प्रभवः कलिः। नानुद्विष्टि कलिं सम्राट् सारङ्ग इव सारभुक्, कुशलानाशु सिद्ध्यस्ति नेतराणि कृतानि यत्। किं नु वालेषु शूरेण कलिना धीरभीरुणा, अप्रमत्तः प्रमत्तेषु यो वृको निषु वर्तते। उपवर्णितमेतद्वः पुण्यं पारीक्षितं मया, वासुदेव कथोपेत माख्यानां यदपृच्छत। या यः कथा भगवतः कथनीयो रुकुर्मणः, गुणकर्माश्रयः पुंभिः संसेव्यस्ता बुभूषिभिः। ऋषयः ऊचुः सूत जीव समः सौम्य, शाश्वतीर्विशदं यशः। यस्तं संससि कृष्णस्य मर्त्या नामामृतं हिनः, कर्माण्यस्मिन् ननाश्वासे धूमधूम्रात्मना भवान्। अपाययति गोविन्द पादपद्मासवं मधु, तूलयामालवेनापि न स्वर्गं न पुनर्भवं। भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुतशिशः, को नाम तृप्येदरसवित्कथायां महत्तमैकान्तपरायणस्य। नांस्तं गुणानाम गुणस्य जगमूर योगेश्वराये भवपाद्ममुख्यः, तन्नो भवान् वै भगवत् प्रधानो महत्तमैकांत परायणस्य। हरे रुदारं चरितं विशुद्धं शुश्रूषतां नो वितनोति विद्वन्। स वै महाभागवतः परीक्षित येनापवर्गाख्यमदभ्रबुद्धिः, ज्ञानेन वैयासकसिद्धतेन भेजे खगेन्द्र धजपादमूलं। तन्नः परं पुण्यमसंवृतार्थ मख्यानमत्यद्भुतयोगनिष्ठम्, अख्याह्यनस्ताचरितोपपन्नं पारीक्षितं भागवताभिरामम्। सूत उवाच, अहो वयं जन्मवृतोद्यहास्म, वृद्ध्यानुवृत्त्यापि विलोम जातः। दौर्बल्यमाधिं विधुनोति शीघ्रं महत्तमानामभिधानयोगः, कुतः पुनर्गृणतौ नाम तस्य महत्तमैकान्तपरायणस्य। योऽनन्तशक्तिर्भगवानन्तो महद्गुणत्वाद् यमनन्तमाहुः, एतावतालं ननु सूचितेन गुणैरसाम्यनतिसायनस्य। हित्वेतरान् पार्थ यतो विभूतिर्यस्साङ्घ्रिरेणुं जुषतेऽनुभिप्सुः, अथापि यत्पादनखावसृष्टं जगद्विरिञ्चोपहृतार्णवः। शेषं पुनात्यन्यतमो मुकुन्दात् को नाम लोके भगवत्पदार्थः, यत्रानुरक्तः सहसैव धीरा वाप्येह देहादिषु सङ्गमूढं। व्रजन्ति तत्पारमहंस्यमन्तं यस्मिन्न हिंसोपशमः स्वधर्मः। अहं हि पृष्टोर्यमणो भवद्भिराचक्ष आत्मावगमौत्र यावान्, नभः पतन्त्यात्मसमं पतत्रेण तथा समं विष्णुगतिं विपश्चितः। एकदा धनुरुद्यम्य विचरन् मृगयां वने, मृगानुगतः श्रान्तः क्षुदितो श्रीसुतो भृशं जलाशयमक्षछाणः,
प्रविवेश तमाश्रमं ददर्श मुनिमासीनं शान्तं मीलितलोचनं प्रतिरुद्धेन्द्रिय प्राण मनोबुद्धिमुपारतं स्थानत्रयात् परं प्राप्तं ब्रह्मभूतमभिक्रयं विप्रकीर्णजटाच्छन्नं रौरवेण जिनेन च विशुष्यत्तालुरुदकं तथा भूतमया चत अलब्धत्रेण भूम्यादि रसं प्राप्तर्घसूनतुः अवज्ञातमिवात्मानं मन्यमानश्चुकोपः अभूतपूर्वः सहसा क्षुत्रिराभ्यामदीर्तात्मनः ब्राह्मणं प्रत्युभूद्ब्रह्मन् मत्सरो मन्युरेव च स तु ब्रह्म ऋषेरंसे गता सोमूरगमरुषा विनिर्गच्छन्धनुस्कोट्य निधाय पूरमागमत् एष किं निभृताशेष करणो मीलिते क्षणः मृषा समाधिराहोषित् किं नु स्याच्छत्रबन्धुभिः तस्य पुत्रोति तेजस्वी विहरन् बालकोर्भकैः राज्ञाघं प्रापितं तातं श्रुत्वा तत्रेदमब्रवीत् अहो अधर्मः पालानां पिन्नां बलिभुजामिव स्वामीनघ्यं यद्दासानां द्वारपानां सुनामिव ब्राह्मणे हि छत्रबन्धुर्हि द्वारपालो निरूपितः स कथं तद्गृहे द्वास्थः सभाण्डं भोक्तुमर्हति कृष्णे गते भगवति शास्त्रयुत्पथगामिनां तद्भिन्नसेतु नद्याहं सास्मि पश्यतमेवलम् इत्युक्तारो स ताम्राक्षो वयश्यानृसिबालकः कौशिकाप्यपस्पृश्य वाग्वज्रं विससर्जः इति लङ्घितमर्यादं तक्षकः सप्तमेहनि दंक्षति स्म कुलाङ्गारं चोदितो मे ततद्रुहं ततोभ्येत्य श्रमं बालो गले सर्पकलेवरं पितरं पृच्छ दुःखार्तो मुक्तकण्ठोरुरोधः सवा आङ्गीरसो ब्रह्मन् श्रुत्वा सूतविलापनम् उन्मील्य सनकै नेत्रे दृष्टा स्वांसे मृतोरगं विसृज्य पुत्रं पप्रच्छ वत्स कस्माद्धिरोदिषि केन वातेह प्रकृति मित्युक्तः स न्यवदयेत् निशम्य सप्तमतदर्हं नरेन्द्रं स ब्राह्मणोनात्मजमाभ्यनन्दत् अहोवतां हो महदज्ञते कृतत् मल्पीयसि द्रोह उरुर्दमोधृतः न वै निभिर्नरदेवं पराख्यं सम्मार्तुमर्हस्याविपक्वबुद्धे यत्तेजसा दुर्विसहेन गुप्ता विन्दन्ति भद्राण्यकुतो भयाः प्रजाः अलक्ष्यमाणे नरदेवनाम्नि रथाङ्गपाणा वयमङ्गलोकः तदा हि चौरप्रचुरो विनिक्षेत्यरक्षमाणो विवरूथ वक्षणात् तदद्य नः पापमुपेतनाद्वयं यन्नष्टनाथस्य वसोर्विलुम्पकात् परस्परं घ्नति सपन्ति वृञ्जते पशून् स्त्रियोर्थान् पुरुदस्य भोजनः तदा यधर्मश्च विलीयते नृणां वर्णाश्रमाचार्ययुतस्त्रयीमयः ततोऽर्थकामाभिनिवेशितात्मनां शूणां कपीनामिव वर्णशङ्करः धर्मपालो नरपतिः स तु सम्राड्बृहच्छ्रवः साक्षान् महाभागवतो राजर्षिहयमेधयाट् क्षुत्रिश्रमयुतो दीनो नैवास्मच्छापमर्हति अपापेषु सभृद्धोषु बालेनापक्वबुद्धिना पापं कृतं तद्भगवान् सर्वात्मा क्षन्तमर्हति तिरस्कृता विप्रलब्धः सप्तः क्षिप्ता हता अपि नस्य तत्प्रतिकुर्वन्ति तद्भक्तः प्रभवोऽपि हि इति पुत्रकृताघ्नेन सोऽनुत्तप्तो महामुनिः स्वयं विप्रकृतो राज्ञा नैवाघं तदचिन्तयत् प्रायशः साधवो लोके परद्वन्द्वेषु योजितः न व्यथयन्ति न रिष्यन्ति यत आत्मा गुणाश्रयः इति श्रीमद्भागवते महापुराणे पारमहंसं संहितायां प्रथमस्कन्धे विप्रसापोल्लम्भनं नामाष्टमोऽध्यायः।